अनुरूपा पत्नी। महापुरग्रामे महादेवः नाम कृषिकस्य पुत्रः आसीत्। सः कृषिकार्ये पितुः साहाय्यम् अकुर्वन् सर्वदा राजकुमारी परिणीतव्या इति दिवास्वप्नं पश्यति स्म। एतत् सर्वदा दृष्ट्वा अत्यन्तम् असन्तुष्टः तस्य पिता तं गृहात् निष्कासितवान्। महादेवः तं शुभसङ्केतं मत्वा साक्षात् राजधानीं गत्वा मातुलस्य सिद्धरामस्य गृहं प्रविष्टवान्। सिद्धरामः पूर्वं सैनिकरूपेण कार्यं कुर्वन् स्वधैर्यसाहसकारणतः राजतः पारितोषिकादिकं प्राप्तवान् आसीत्। इदानीं सिद्धरामस्य पुत्री मल्लिका राजकुमार्याः प्रियंवदायाः मुख्यसखी आसीत्। सुलक्षणोपेतं दृढकायं महादेवं दृष्ट्वा सिद्धरामः बहु सन्तुष्टः जातः। एतादृशस्य कृते राजास्थाने कार्यस्य दापनं न क्लेशाय। गच्छता कालेन पुत्र्या मल्लिकया सह एतस्य विवाहं कृत्वा स्वगृहे एव वासं कारयितुं शक्येत इति चिन्तितवान् सः। अनन्तरदिने सः स्वचिन्तनं महादेवं निवेदितवान्। राजास्थाने उद्योगप्राप्तिप्रस्तावः तु महादेवाय नितराम् अरोचत। किन्तु सिद्धरामस्य पुत्र्याः मल्लिकायाः परिणयः तस्य प्रियः न आसीत्। यदि मम आशयम् इदानीम् एव प्रकाशयेयं तर्हि राजास्थानस्य प्रवेशः एव न भवेत्। अतः आदौ राजास्थानप्रवेशः भवतु, ततः यथोचितं चिन्तयितुं शक्यते इति निर्णीय सः अस्तु इति उक्तवान्। सिद्धरामः महादेवाय सैनिककार्यं दापयितुम् इष्टवान्, किन्तु एतत् न अङ्गीकृतवान् महादेवः। खड्गं खेटकादिकं च गृहीत्वा ग्रामात् बहिः गत्वा शैलवनप्रदेशेषु अटितुम् अहं न इच्छामि इति उक्तवान् सः। एवं तर्हि रात्रौ नगरस्य रक्षणं कुर्वन् भटरूपेण कार्यं करोतु इति उक्तवान् सिद्धरामः। महादेवः एतदपि निराकुर्वन् रात्रौ दण्डं गृहीत्वा वीथिकासु भ्रमणम् अहं न इच्छामि, एतत् मम अगौरवाय भवति इति उक्तवान्। एतानि वचनानि श्रुत्वा मल्लिका तम् अपृष्ट्वा एव रात्रौ घण्टावादनकार्यं तस्मै दापितवती। प्रतिदिनं रात्रौ तेन प्रतियामं यामसूचकः घण्टानादः करणीयः आसीत्। कार्यार्थं गच्छतः तस्य मासः अतीतः चेदपि तेन राजकुमार्याः दर्शनं न प्राप्तम्। राजकुमारी दर्शनकुतूहलं निरोद्धुम् अशक्नुवन् सः तस्मिन् परिसरे वाटिकाकार्यं निर्वहन्तं वृद्धं, राजकुमारी एतेन मार्गेण कदा आगमिष्यति इति पृष्टवान्। तदा वृद्धः हसन्, राजकुमार्याः अत्र आगमनस्य आवश्यकता का? सा दूरे स्थितायाः उन्नतायाः भित्तेः अन्यस्मिन् पार्श्वे विद्यमानायां वाटिकायां स्वसखीभिः सह विहरति। तत्रैव विद्यमाने तटाके जलक्रीडां करोति, अनन्तरम् अन्तःपुरं प्रति गच्छति। तथापि राजकुमारी द्रष्टव्या एव इति अस्ति चेत् द्वित्रान् मासान् यावत् निरीक्षां करोतु। महाराजः तस्याः विवाहार्थं वरान्वेषणं कुर्वन् अस्ति। विवाहदिने वयं सर्वे तां द्रष्टुं शक्नुयाम इति उक्तवान्। राजकुमार्याः कृते वरान्वेषणं प्रचलति इति श्रुतवतः महादेवस्य हृदये
महती वेदना उत्पन्ना। इतोपि विलम्बः क्रियते चेत् तां प्राप्तुं न शक्यते इति मत्वा सः एकम् उपायं चिन्तितवान्। तदनुसारं सः अनन्तरदिने सायंकाले या दासी राजकुमार्याः कृते पुष्पाणि नयति स्म तया सह सम्भाषणं कुर्वन् एकं पत्रं तस्याः कण्डोले स्थापितवान्। दासी एतत् न ज्ञातवती। तस्मिन् सः लिखितवान् आसीत्, भवत्याः कृते एव अहं 10 योजनदूरे स्थितात् ग्रामात् आगतवान् अस्मि। एतदर्थम् अहं घोरं वनं नदीं च अतिक्रम्य शैलमार्गेण सञ्चरन् बहुधा कष्टम् अनुभूतवान् अस्मि। एतत् सर्वं भवत्याः कृते एव। इदानीं रात्रौ घण्टावादनकार्यक्रममपि भवत्याः कृते एव कुर्वन् अस्मि। महापुरस्य महादेवः इति। परन्तु दासी यदा पुष्पकण्डोलं स्वीकृत्य गतवती तदनन्तरम् अनेकविधभयैः सः ग्रस्तः अभवत्। यदि राज्ञः कोपः भवति तर्हि सः कठोरदण्डनं ददाति इति सर्वे प्रासादस्य कर्मकराः वदन्तः भवन्ति सदापि। मम दुरदृष्टवशात् यदि राजकुमारी मया लिखितं पत्रं राज्ञे दर्शयेत् तर्हि मम परिस्थितिः का स्यात् इति न ज्ञायते इति चिन्तयन् सः भीतः जातः। स्वेन कृतेन कार्येण कष्टम् अधिकं जातं किल इति चिन्ताक्रान्तः अपि जातः सः। एतस्मात् सः तस्यां रात्रौ उन्मत्तः इव अभवत्। तस्यां रात्रौ महादेवः प्रथमयामे घण्टानादं न कृतवान् एव। द्वितीययामे युगपत् त्रिवारं घण्टानादं कृतवान्। त्रिवारं घण्टानादं श्रुतवतः राज्ञः जागरणम् अभवत्। अनुक्षणं सः उत्थाय हंसतूलिकातल्पे उपविष्टवान्। प्रतिदिनं तृतीये यामे राजा उत्तिष्ठति स्म। दासीजनाः मां किमर्थं न उत्थापितवन्तः इति आश्चर्यम् अनुभवन् सः कोपेन करताडनं कृतवान्। करताडनं श्रुत्वा अनुक्षणम् आगतवतीः दासीः सः कोपेन निन्दितवान्। अनन्तरं नित्यकर्माणि समाप्य यदा उपहारार्थं गतवान् तदा पाकशालायाम् अन्धकारः आसीत्। किमर्थम् एवम् इति चिन्तयन् उपविष्टवान् राजा। परन्तु समयः जातः चेत् अपि चतुर्थघण्टानादः न श्रुतः। तदा सः भटान् आहूय विचारितवान्। तदा ज्ञातं यत् तृतीययामः एव इतोपि न समाप्तः इति। एतत् ज्ञात्वा नितरां कुपितः राजा तत्क्षणे एव महादेवम् आह्वातुं भटान् प्रेषितवान्। राज्ञः आह्वानं ज्ञात्वा महादेवः चिटिकायाः विषयं राजा ज्ञातवान् अस्ति। इदानीं शूलारोपणम् अन्यघोरदण्डनं वा मां भविष्यति एव इति चिन्तयन् ततः पलायनं कर्तुम् इतस्ततः दृष्टवान्। परन्तु शूलायुधं गृहीतवन्तः भटाः एतम् एव तदेकदृष्ट्या पश्यन्तः आसम्। अतः महादेवः अनन्यगतिकया भटैः सह गतवान्। महादेवं दृष्ट्वा राजा क्रोधेन, प्रतियामं भवता एव रात्रौ घण्टानादः क्रियते किम् इति पृष्टवान्। भयेन महादेवस्य मुखतः स्वरः एव न आगतः। सः अङ्गीकारपूर्वकं शिरः चालितवान्। एतद्दृष्ट्वा राज्ञः मनसि करुणा उत्पन्ना। सः मृदुस्वरेण, कति दिनेभ्यः भवान् एतत् कार्यं कुर्वन् अस्ति इति पृष्टवान्। महाराज,
द्वितीयः मासः समाप्तप्रायः इति उक्तवान् महादेवः। राजा तं परीक्ष्यादृष्ट्या दृष्ट्वा भवान् आजानुबाहुः दृढकायः च अस्ति। भवान् सैनिककार्ये योजनीयः आसीत्, परन्तु भवते घण्टानादकार्यं कः दत्तवान् इति न जाने। अस्तु, सप्ताहं यावत् जागरूकतया एतत् एव कार्यं करोतु। अनन्तरं सैन्ये भवन्तं योजयिष्यामि। भवान् खड्गं गृहीत्वा एकत्र तिष्ठति चेदेव शत्रवः धावन्ति इति उक्तवान् हसन्। महादेवः राजानं नमस्कृत्य अहो देवो दयालुः इति स्वगतं वदन् ततः प्रस्थितवान्। तथापि राजा कदाचित् पत्रविषयं ज्ञात्वा मह्यं दण्डनं दद्यात् इति भयं तु तस्य मनसि आसीत् एव। सः शिरः अवनमय्य दुर्गस्य द्वारसमीपे यदा गच्छन् आसीत् तदा मल्लिका तस्य पुरतः आगत्य भवान् यदा स्वस्य कुग्रामं त्यक्त्वा अत्र आगतः तदा एव मया ज्ञातं यत् मदर्थम् एव भवान् आगतवान् इति। भवतः मनसः भावं प्रदर्शयितुं पुष्पकण्डोलस्य आवश्यकता आसीत् वा? पुष्पहारेण राजकुमार्याः अलङ्कारः मया एव क्रियते इति कारणतः तत् पत्रं मया प्राप्तम्। यदि तत् पत्रं राजकुमारी प्राप्तवती स्यात् तर्हि सा एतत् मह्यम् एव लिखितम् इति मत्वा भवते दण्डनम् अदास्यत्। मम पिता अचिरात् एव आवयोः विवाहं कर्तुं प्रयत्नं कुर्वन् अस्ति। एवं स्थिते अपि कः सङ्कोचः भवतः? पत्रे अपि मम नाम लिखितुं सङ्कोचः भवतः? एतस्मात् भवान् स्वस्य ग्रामीणत्वम् एव प्रमाणीकृतवान् तावदेव इति हसन्ती उक्त्वा अन्तःपुरं प्रति धावितवती। मल्लिकायाः वचनं श्रुत्वा अहो दैवात् अहं रक्षितः इति स्वगतं वदन् दीर्घं निःश्वसितवान् महादेवः। अविचिन्त्य कृतस्य व्यवहारस्य परिणामतः महान् अपायः आपतिष्यत्, किन्तु सौभाग्यवशात् स च अपगतः। मादृशाः सामान्याः आकाशस्थानि नक्षत्राणि प्राप्तुं प्रयत्नं न कुर्युः। दिनद्वयं मया महत् कष्टम् अनुभूतम्। यदि मल्लिका न स्यात् तर्हि प्रायः मम मरणदण्डम् एव अभविष्यत्। अलं राजकुमार्याः परिणयचिन्तनेन मल्लिका सुन्दरी चतुरा च अस्ति। सा एव मम अनुरूपा पत्नी इति निर्णीतवान् महादेवः। कथा समाप्ता।